ओम अवैधव्यम च सौभाग्यम देहि त्वं मम सुब्रते पुत्रान् पौत्रांश्च सौख्यम च ग्रहाणार्धं नमोऽस्तुते। ओम श्री चंडिकाये नमः। आज आप एक बड़ा ही दिव्य मंत्र श्रवण करने वाले हैं। यह एक अलौकिक मंत्र है। इस मंत्र को श्रवण करने से पति की आयु 4 गुना बढ़ जाती है, पुत्र और पुत्री को कभी भी कष्ट नहीं होता। कहा जाता है कि इस मंत्र को यदि लगातार कोई महिला जाप करती है तो उसके बच्चे हमेशा सुखी और निरोगी रहते हैं, और पति को तो काल भी नहीं खोज सकता, काल भी उसका कुछ नहीं बिगाड़ सकता। इस मंत्र को लगातार नित्य प्रतिदिन जप करने का विधान बताया जाता है। गाय के गोबर में घी की आहुति डालते हुए इस मंत्र का यदि लगातार हम जप करते हैं तो पति निरोगी हो जाता है। पति के ऊपर किसी भी प्रकार का कष्ट आया हो वह टल जाता है। यह विशेष मंत्र है। घर परिवार में कष्ट और कलह है और पुत्रों को संतान को यदि कष्ट हो तब भी इस मंत्र का प्रयोग किया जाता है। अनुष्ठान के तहत नित्य प्रतिदिन इस मंत्र को 1 माला से 11 माला जप करने पर हर प्रकार का पुत्र और पुत्री का कष्ट दूर हो जाता है और सभी निरोगी होते हैं। चलिए इस दिव्य मंत्र को श्रवण करते हैं। विधि विधान के लिए मुख्य चैनल विजिट करिएगा। इसका हमने एक पूरा वीडियो बनाया है जो कि जल्दी रिलीज होगा। इस मंत्र का प्रथम प्रयोग सत्यवान सावित्री के द्वारा किया गया है, ऐसा कुछ तंत्र शास्त्रों में वर्णन है। चलिए सुनते हैं। ओम अवैधव्यम च सौभाग्यम देहि त्वं मम सुब्रते पुत्रान् पौत्रांश्च सौख्यम च ग्रहाणार्धं नमोऽस्तुते। ओम अवैधव्यम च सौभाग्यम देहि त्वं मम सुब्रते पुत्रान् पौत्रांश्च सौख्यम ग्रहाणार्धं नमोऽस्तुते। ओम अवैधव्यं च सौभाग्यं देहि त्वं मम सुब्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्धं नमोऽस्तुते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुप्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तुते। ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुप्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तुते। ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुप्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तुते। ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुप्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तुते। ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुप्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तुते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुब्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्धं नमोऽस्तुते। ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुब्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्धं नमोऽस्तुते। ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुब्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तुते। ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुब्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तुते। ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुप्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तुते। ॐ
अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ
अवैधव्यं च सौभाग्यं देहि त्वं मम शुभ्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते अवैधव्यं च सौभाग्यं देहि त्वं मम सुप्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुप्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुप्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुप्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुप्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते अवैधव्यं च सौभाग्यं देहि त्वं मम सुब्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुब्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम शुभ्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुप्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुप्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुप्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुप्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुप्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते अवैधव्यं च सौभाग्यं देहि त्वं मम सुब्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुब्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम शुभ्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुप्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुप्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुप्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुप्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोस्तुते ॐ
अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहणार्घं नमोऽस्तु ते ॐ
अवैधव्यं स सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्राश्च सौख्यं च ग्रहणार्घं नमोऽस्तुते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्राश्च सौख्यं च ग्रहणार्घं नमोऽस्तुते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्राश्च सौख्यं च ग्रहणार्घं नमोऽस्तुते ॐ अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रान् पौत्राश्च सौख्यं च ग्रहणार्घं नमोऽस्तुते